वर्तते। वस्तुतः यदुवीरस्वरूपशास्त्री महाभागाः शास्त्रीं तिरुपतिस्थ राष्ट्रीयसंस्कृतविद्यापीठे इदानीं केन्द्रीयसंस्कृतविश्वविद्यालयत्वेन परिगणयामः। तत्र शास्त्रीम् उत्तीर्य ततः परम् आचार्यकक्षां श्री राजीव गान्धी परिसरे आचार्यमपि समापितवन्तः। ततः परं अत्र शास्त्र मर्मज्ञानाम् आचार्याणां रमाकान्त पाण्डेय महाभागानां सन्निधौ सभाष्यम् अत्र अधीतवन्तः इमे वर्तन्ते। अत्र सभाष्यम् इत्यत्र साकल्यार्थे समासः, अव्ययीभावसमासः साकल्यार्थे, तो हि सम्पूर्णं भाष्यम् अत्र कौमुदी लघुसिद्धान्त कौमुदीतः भाष्यं यावत् ते अधीतवन्तः। एवमेव अधुना ते बिहार प्रदेशे विद्यमाने दर्भांग संस्कृत विश्वविद्यालये सहायकाचार्यरूपेण कार्यं कुर्वाणाः वर्तन्ते। सहृदयाः अपि च शास्त्रविज्ञाः वर्तन्ते इमे। तेषां कृते अहम् अस्य गणस्य पक्षतः स्वागतं व्याहरामि, अपि च तान् अहं सप्रश्रयम् अनुरुन्धे समासविषयमधिकृत्य सर्वान् उद्बोधयन्तु इति। धन्यवादः। श्रूयते किल मम ध्वनिः? श्रूयते श्रूयते। एवं योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। महदिदं भागधेयं यदत्र अस्मिन् गैर्वाणाः वयम् इत्याख्ये आन्तर्जालिके कार्यक्रमे वयं सर्वेपि समवेताः। अयञ्च कार्यक्रमः मधुकेश्वर भट्टादिभिः समारब्धः। इतरे च विद्वांसः अत्र सम्बद्धाः। ते सर्वेपि प्रणम्याः। यतो हि एतादृशः कार्यक्रमाः यदा भविष्यन्ति तदैव अस्माकं शास्त्राणि संस्कृतिश्च सुरक्षिता भविष्यति। किंच अनेन व्याजेन परस्परं ये खलु दूरे स्थिताः सन्ति तेषां वचांसि अपि श्रोतुं पारयामः। इतोपि किम् अहम् अधिकं वदामि, आचार्यैः मधुकेश्वर भट्ट महाभागैः अहम् अत्र समासविषयम् आदाय व्याख्यातुं सूचितः। अतः तेषाम् एव सूचनाम् अङ्गीकृत्य अहम् अत्र किञ्चित् वक्तुम् अभिलषामि। वस्तुतः नाहं विद्वान्, अपि तु गैर्वाणः एव, संस्कृतसेवकः एव। अतः अधुनापि अहं छात्रः एव। इदानीमपि अहम् अधीयानः। नाहम् आत्मानं विद्वान् सम्मन्ये। अतः यथामति तथा अत्र समासविषये किञ्चित् विवृणोमि। तत्र समासस्य अस्माकं संस्कृत व्यवहारे महती उपयोगिता अस्ति। वयं पदे पदे समास विषयक पदानि प्रयुञ्ज्महे। तत्र समासस्य या चर्चा विविधेषु ग्रन्थेषु कृता वर्तते, तर्हि समासस्य या चर्चा शास्त्रे विहिता अस्ति सा चर्चा तावत् अतीव विस्तृता अस्ति। अस्माभिः अत्र निर्दिष्टे काले कियान् विचारः प्रस्तोतुं शक्यः इति तु तत्र विद्वांसः विदन्त्येव। तथापि
जानन्त्येव भवन्तः सर्वे यत् श्रीमता भट्टोजी दीक्षितेन अष्टाध्यायीम् अतिक्रम्य वैयाकरण सिद्धांत कौमुदी इत्याख्यो महान् ग्रन्थो निर्मायि। तत्र च ग्रन्थे आदौ संज्ञाप्रकरणं, परिभाषाप्रकरणं, सन्धिप्रकरणं, षड्लिङ्गप्रकरणं, अव्ययप्रकरणं, स्त्रीप्रकरणं, कारकप्रकरणं, ततः परं समासप्रकरणम् इत्यादि क्रमश्च समालम्बि। तत्र खलु समासनिरूपणम् एव कुतो अकारी भट्टोजी दीक्षितेन, कुतो न खलु अन्यत् किंचित् तिगन्त तद्धितादि प्रकरणस्य निरूपणम् अकारी इति खलु जिज्ञासा जायते। विभक्त्यर्थ निरूपणात् परं समास निरूपणस्यैव प्रसंग रूप संगतेः सत्वात् इति अस्माभिः तत्र समाधिः वक्तुं शक्यते। तर्हि इदानीं या विचिकित्सा अस्माभिः उद्भाविता तत्र समाधानं दीयते। विभक्त्यर्थ निरूपणात् परं समास निरूपणस्यैव प्रसंग रूप संगतेः सत्वात् श्रीमता भट्टोजी दीक्षितेन विभक्त्यर्थ निरूपणात् परं समासस्य निरूपणं व्यधायि। अत्र अयम् आशयः जानन्तु भवन्तः। तत्र वृद्धानां व्यवहारः वर्तते यत् न असंगतं प्रयुञ्जीत इति। नाम यद्यत् अनन्तरं निरूप्यं तत्तत् संगतं भवति इति। तर्हि भट्टोजी दीक्षितेन विभक्त्यर्थ निरूपणात् परं सिद्धांत कौमुद्यां समासार्थस्य निरूपणं कृतमस्ति। तर्हि तत्र का संगति अस्ति इति अस्माभिः आदौ विचार्यते। तर्हि तत्र संगतिः तावत् शास्त्रेषु षोडा परिकीर्तिता अस्ति। सप्रसंगः पोद्घातो हेतुतावसरस्तथा निर्वाहकैक्य कार्यैक्ये षोडा संगतिरिष्यते इति। तर्हि का इयं संगतिः इति अस्माभिः इदानीम् अवश्यं विचारणीया। यतोहि सर्वत्रापि एकस्य विषयस्य निरूपणात् परम् अपरस्य विषयस्य यदा निरूपणं शास्त्रकृद्भिः विधीयते तदा तत्र संगतिः अवश्यं भवत्येव। तर्हि प्रकृते संगतेः किं स्वरूपम् इति इदानीं मया प्रतिपाद्यते। तर्हि शास्त्रेषु संगतेः लक्षणं किंचित् अस्माभिः प्राप्यते। अनन्तराभिधान प्रयोजक जिज्ञासा जनक ज्ञान विषय स्मरणानुकूल संबंधः संगतिः। एतादृशं लक्षणं संगतेः अस्माभिः लभ्यते। तर्हि अनन्तराभिधान प्रयोजक जिज्ञासा जनक ज्ञान विषय स्मरणानुकूल संबंधः संगतिः। अस्याः संगतेः प्रकृते समन्वयः अस्माभिः विधेयः। यतोहि विभक्त्यर्थ निरूपणात् परं समासार्थ निरूपणे संगति का इति चेत् प्रसंग रूपा संगति। तत्र प्रसंग रूप संगतौ संगति पदार्थः कः इति निरूप्यते। इदानीं तस्य लक्षणं च अस्माभिः इदानीं प्रोक्तम्। इदानीं समन्वय प्रकारः अत्र अस्माभिः विधीयते। तर्हि संगतेः लक्षणम् अस्माभिः कृतम्। अनन्तराभिधान प्रयोजक जिज्ञासा जनक ज्ञान विषय स्मरणानुकूल संबंधः संगतिः। तथा हि समन्वयः विभक्त्यर्थ निरूपणानन्तरं समासार्थ निरूपणे अनन्तराभिधानं। नाम अत्र समासार्थ निरूपण रूपमेव अनन्तराभिधानं। नाम विभक्त्यर्थ निरूपणात् परम् अनन्तराभिधानं कस्य? समासार्थ निरूपणस्यैव। तस्मात् अनन्तराभिधानम् इत्युक्ते
समासार्थ निरूपण रूपम तत् समासार्थ निरूपण प्रयोजिका जिज्ञासा का अस्ति तर्हि समासार्थ निरूपण प्रयोजिका जिज्ञासा तु समासार्थ ज्ञानम में जायताम समासार्थ ज्ञानम में जायताम इत्याकारिका इच्छा रूपा एव अत्र जिज्ञासा एवं च अनंतराभिधान प्रयोजक जिज्ञासा एतावत् पर्यन्तम् अस्माभिः लक्षणस्य समन्वयः विहितः अग्रे अनंतराभिधान प्रयोजक जिज्ञासा जनक ज्ञान विषय स्मरणानुकूल संबंधः संगतिः एवं च अनंतराभिधानम समासार्थ निरूपण रूपम समासार्थ निरूपण प्रयोजिका जिज्ञासा समासार्थ ज्ञानम में जायताम इत्याकारिकेच्छा रूपा जिज्ञासा इदानीं तादृश इच्छा जनकम ज्ञानम किं भविष्यति तदा समासार्थ ज्ञानम मदिष्ट साधनम इत्याकारकम ज्ञानम तर्हि लक्षण समन्वये तृतीयं सोपानम् अस्माभिः प्राप्तम् न तृतीयं सोपानं नाम आदौ अनन्तराभिधानं ततः परं तादृश अनन्तराभिधान प्रयोजिका जिज्ञासा ततः परं तादृश जिज्ञासा जनकं ज्ञानम् एतावत् वयम् आगतवन्तः एवं च तादृश इच्छा जनकं ज्ञानं समासार्थ ज्ञानं मदिष्ट साधनम् इत्याकारकं ज्ञानम् तज्ज्ञान विषयः समासार्थः इति चतुर्थं सोपानम् अस्माभिः लक्षण समन्वये प्राप्तम् एवं च तर्हि अनन्तराभिधान प्रयोजक जिज्ञासा जनक ज्ञान विषयः एतावत् पर्यन्तं समन्वयः जातः अनन्तराभिधानं समासार्थ निरूपणम् तत् समासार्थ निरूपण प्रयोजिका जिज्ञासा समासार्थ ज्ञानम में जायताम इत्याकारक इच्छा रूपा जिज्ञासा तादृश इच्छा रूपम जनकम ज्ञानम समासार्थ ज्ञानम अधिष्ट साधनम इत्याकारकम ज्ञानम तज्ज्ञान विषयः समासार्थः ततः परम स्मरणानुकूल संबंधः एव संगति तर्हि अत्र प्रकृते समासार्थ स्मरणानुकूल संबंधः कः तदा उच्यते विभक्त्यर्थाश्रित उद्देश्यता निरूपित समासनिष्ठ विधेयताश्रयत्व रूप संबंधः इयमेव अत्र संगतिः वर्तते सा च संगतिः षोढा इति मया प्रतिपादिता एवं च लक्षण समन्वयः अस्माभिः कृतः तदग्रे अस्माभिः इदानीं गम्यते एवं च प्रकृते सप्रसंगः उपोद्घातः हेतुता अवसरस्तथा निर्वाहकैक्य कार्यैक्य षोढा संगतिरिष्यते तर्हि एतासु संगतिषु का संगति प्रकृते अस्ति तदा पूर्वमेव मया प्रोक्तं प्रसंग रूप संगतिः अत्र वर्तते एवं च तर्हि प्रसंगस्य किं लक्षणं तदा तत्र टीकाकृतभिः तत्तत् ग्रंथेषु लिख्यते स्मृतस्य उपेक्षानर्हत्वं प्रसंगः स्मृतस्य उपेक्षानर्हत्वं प्रसंगः तथा च प्रकृते विभक्त्यर्थाश्रित निरूपितं किम् इति विचारे नाम विभक्त्यर्थ आश्रित निरूपितं किं भविष्यति इति यदा एतादृशः विचारः अस्माभिः क्रियते तदानीं समासस्य विस्मरणं जायते एवं च स्मृतस्य समासस्य उपेक्षानर्हत्वम् एतादृशः अत्र प्रसंगः अस्ति एवं च एतादृशं प्रसंगरूप संगतिम् आदाय एव श्रीमता भट्टोजी दीक्षितेन विभक्त्यर्थ निरूपणात् परं समासार्थ निरूपणं कृतम् इति एतावता अस्माभिः किं ज्ञातं समासार्थस्य निरूपणं कारकात् परमस्ति तद्ज्ञातं तत्र संगति ज्ञाता तदग्रे द्वितीया विचारः अस्माभिः यत्र उपस्थाप्यते ननु कोऽयं समासः
यतो हि अस्माकं यः विषयः अस्ति समासार्थविचारः अथवा समासविचारः उच्यते चेत् तदानीमपि समासार्थविचारः इत्येव फलति। तर्हि कोऽयं समासः, का वा समासपदस्य व्युत्पत्तिः इति इदानीम् अस्माभिः विचार्यते। अयं समासशब्दः व्याकरणशास्त्रे तावत् त्रिधा व्युत्पाद्यते। त्रिभिः प्रकारैः समास शब्दस्य व्युत्पत्तिः अस्माभिः कर्तुं शक्या। तत्र आदौ समपूर्वकात् अस्यतेः भावे इत्यनेन सूत्रेण घञ् प्रत्यये समास शब्दः निष्पाद्यते। तर्हि तत्र समसनं समासः इति घयन्तस्य समास शब्दस्य अर्थः। तत्र अनेकस्य पदस्य एकपदी भवनं समासः इति भावे सूत्रेण भावघयन्तस्य समास शब्दस्य अर्थः इति एका व्युत्पत्ति। द्वितीया अपि व्युत्पत्तिः दृश्यते। तत्र कर्मणि घञ् प्रत्ययः इति द्वितीया व्युत्पत्तिः। समस्यते असौ समासः इति व्युत्पत्ति यदा अस्माभिः क्रियते तदानीं कर्मणि केन सूत्रेण घञ् प्रत्ययः इति विचारः अपि विधेयः। तर्हि तत्र अकर्तरि च कारके संज्ञायाम् इति सूत्रेण कर्तृभिन्ने कारके संज्ञायाम् घञ् प्रत्ययः विधीयते। तर्हि समस्यते असौ समासः इति व्युत्पत्त्या अकर्तरि च कारके इति सूत्रेण कर्मणि घञ् प्रत्यये निष्पद्यते। एवं च अयं द्वितीया तावत् पद्धतिः। एवं च तृतीयः अपि तत्र व्युत्पत्तिः वर्तते। इयं या व्युत्पत्तिः अस्ति वस्तुतः सिद्धान्तकौमुद्याः तत्र बालमनोरमायां तत्त्वबोधिन्यां वा तत्र कर्मघयन्तस्य भावघयन्तस्यैव व्युत्पत्तिः उपलभ्यते। किन्तु एका अन्यापि व्युत्पत्तिः वर्तते अधिकरणे घञ् प्रत्ययः। इयं च व्युत्पत्तिः तत्र भूषणसारस्य काचित् प्रसिद्धा टीका भवति, शाङ्करी टीका अस्ति। इयं टीका तावत् भाण्डारकर रिसर्च इंस्टिट्यूट पूनातः प्रकाशिता अस्ति। तत्र समास शक्ति प्रकरणे तत्र शंकर महोदयः शाङ्करी टीकायाम् एवं तत्र लिखति, हलश्च इति सूत्रेण अधिकरणे घञ् प्रत्यये समस्यते अस्मिन् इत्यर्थे समासः निष्पद्यते। एवं च तत्र तृतीया पक्षः इदानीम् आगतः। एवं च तृतीये अस्मिन् पक्षे यस्मिन् समुदाये पदद्वयं परस्परं समस्यते सः समुदायः समासः। एवं रीत्या अत्र समास शब्दस्य व्युत्पत्तौ त्रयः पक्षः अस्माभिः शास्त्रेषु प्राप्यते। तर्हि एषु त्रिषु पक्षेषु कः पक्षः ज्यायान् इति यदि विचार्यते चेत् तदानीं तत्र कर्मघयन्तस्य पक्षस्य प्राबल्यं दृश्यते। तस्यैव पक्षस्य अन्यैः शब्दविद्भिः समर्थनं कृतमस्ति। तत्र बालमनोरमाकारः कथयति, तत्र भावघयन्तस्य समास शब्दस्य अंगीकारः यदि क्रियते तदानीम् उत्तरग्रन्थैः सह विरोधः इति तत्र तेन स्वग्रन्थे निरूपितमस्ति।
एवं च तर्हि तत्र कः अभिप्रायः तस्य बालमनोरमाकारस्य इति चेत् तस्य अयम् अभिप्रायः भावघयन्तस्य तु उत्तरसूत्रैः सह न सम्बन्धः कुतः तत्र कः हेतुः तदा कथयति कर्मणि लकारस्य असम्भवात् इति। नाम कर्मणि लकारस्य असम्भवात् तत्र उत्तरसूत्रेषु समस्यते समस्यते इति तत्र कर्मणि लकारः कृतः अस्ति। एवं च कर्मणि लकारे कृते सति तत्र कर्मपरक समस्यते इति तिङन्तस्य प्रयोगः अस्ति। यदि च भावे स्यात् तत्र भावे कर्म पदार्थस्य प्रयोगो न भवति तर्हि सुबन्तं सुबन्तेन समस्यते। तर्हि समस्यते इत्यत्र कर्मणि यः तङ् प्रत्ययः तस्य सुबन्तम् इत्यनेन सह सामानाधिकरण्यं भवति। यदि च भावे समस्यते इति तदानीं कर्मणि इत्यनेन सह सामानाधिकरण्यस्य असम्भवा एव। तस्मात् स एव हेतुः अत्र बालमनोरमाकारस्य वर्तते यत् कर्मणि लकार असम्भवापत्तिः। तस्मात् अत्र समस्यते असौ समासः इति व्युत्पत्ति ग्राह्या इति तत्र मतमस्ति। इदमेव मतं सम्यक् इति भाति। तथापि अन्यदृशा अपि अत्र विचाराः कर्तुं शक्याः। तर्हि एतावत् अस्माकं किमागतं समास शब्दस्य व्युत्पत्ति अस्माभिः एतावता ज्ञाता अस्ति। तदग्रे तृतीयं सोपानम् अस्माकं व्याख्याने भवति। तर्हि समासस्य लक्षणं किम्? समासस्य व्युत्पत्ति इदानीं ज्ञाता। इदानीं समासस्य लक्षणम् अस्माभिः ज्ञेयम्। तर्हि समासस्य बहूनि लक्षणानि अस्माभिः तत्तत् ग्रन्थेषु दृश्यन्ते। तर्हि किं लक्षणं समासस्य निर्दुष्टम् इति विचारः अवश्यं करणीयः। एवं च तर्हि तत्र समासस्य लक्षणमपि अस्माभिः किमर्थं क्रियते, लक्षणस्य किं वा प्रयोजनम्? तर्हि उच्यते व्यावृत्तिः व्यवहारो वा लक्षणस्य प्रयोजनम् इति तावत् बहुषु ग्रन्थेषु लिखितं विद्यते। व्यावृत्तिः व्यवहारो वा लक्षणस्य प्रयोजनम्। तर्हि यस्य कस्यापि लक्षणं क्रियते चेत् तदानीं तल्लक्षणेन कस्यचित् पदार्थस्य व्यावृत्तिर्भवति, अन्यत् फलं च व्यवहारो भवति। तर्हि लक्षणस्य प्रयोजनं व्यावृत्तिः व्यवहारः इति वा। तर्हि प्रकृते समासस्य लक्षणानि यथा उपलभ्यन्ते, समासाधिकार पठितत्वं समासत्वम् इत्यपि लक्षणं प्राप्यते। विभक्ति शून्य पूर्वपदक नाम समुदायत्वं समासत्वम् इत्यपि प्राप्यते। तर्हि निर्दुष्टं लक्षणं किं भविष्यति? इमानि लक्षणानि तावत् टीका ग्रन्थेषु दूषितानि सन्ति। तर्हि तत्र निर्दुष्टं लक्षणम् अवश्यं वक्तव्यम्। तदा तत्र भूषणसारस्य प्रसिद्धा प्रभाटीका भवति। तत्र प्रभाटीकायां पञ्चोली महाभागः समासस्य निर्दुष्टं लक्षणं करोति। व्याकरणशास्त्र प्रणेत्री पाणिन्यादि मुनिकृत संकेत संबंधेन समास पदवत्वं समासत्वम् अथवा एकार्थी भावापन्न पद समुदाय विशेष्यत्वं वा समासत्वम् इदमेव लक्षणं दर्पण टीकायामपि लिखितं वर्तते। तर्हि पाणिनीय संकेत संबंधेन समास पदवत्वं समासत्वम् इत्येव लक्षणं तावत् स्वीकर्तव्यम्। तत्र व्याकरणशास्त्र प्रणेत्री इति पदस्य लक्षणे निवेशे इदमेव तात्पर्यम्
यत्किंचित पुरुषीय संकेत संबंधेन समास पदवत्वं मा भूत्। अन्यथा यत्किंचित पुरुषीय संकेत संबंधेन घटपदमपि समास पदवत्वं स्यात्। अतः यत्किंचिदन्य पुरुषीय संकेत संबंधेन घटपदं समास पदवत्वं मा भूत्। एतदर्थम् अस्मिन् लक्षणे व्याकरण शास्त्र प्रणेत्री पाणिन्यादि मुनिकृत संकेत संबंधेन अर्थात मुनीनां संकेतः यत्र तदेव समास पदवत्वम् इति एतस्य लक्षणस्य आशयः। इदानीम् एतादृशं लक्षणं यदा स्वीक्रियते तदानीं किम् आगच्छति लक्षण स्वीक्रियमाणे। तर्हि एतस्य लक्षणस्य स्वीक्रियमाणे अस्माभिः पूर्वं प्रोक्तं व्यावृत्तिः व्यवहारो वा लक्षणस्य प्रयोजनम्। तर्हि प्रकृते कस्य व्यावृत्ति एतादृश लक्षण स्वीक्रियमाणे कस्य व्यावृत्तिः कः वा व्यवहारः इति इदानीं वक्तव्यम्। तर्हि पाणिनी संकेत संबंधेन उपकृष्णं राजपुरुषः हरिहरौ प्राप्तानन्दः इत्यादौ समासत्व व्यवहारो भवति। अवगतं किल। नाम पाणिनी संकेत संबंधेन समासपदवत्वं समासत्वम् इति लक्षणेन उपकृष्णम् इत्यादिषु स्थलेषु समासत्व व्यवहारः अस्माभिः कर्तुं शक्यः। तर्हि व्यावृत्ति कस्य भवति। यतोहि लक्षणस्य प्रयोजनं व्यवहारः। तर्हि व्यवहारः इदानीं जातः। राजपुरुषः इत्यादिषु स्थलेषु समासः इति व्यवहारः सर्वैरपि क्रियते। तर्हि व्यावृत्ति अनेन लक्षणेन कस्य अभूत् तदा उच्यते। तर्हि व्यावृत्ति पदार्थः कः का नाम व्यावृत्तिः तदा उच्यते इतर भेदानुमितिः एव अत्र व्यावृत्तिः अस्ति। अवगम मूलकात् व्याख्यानात् इत्यर्थः। नाम प्रत्ययः इति उत्तर सूत्रेषु संबध्यते। अर्थात सुप्रत्ययः उत्तर सूत्रे नाम प्रत्यय विधायकानि यानि सूत्राणि तत्र प्रत्ययः इति संबध्यते। तर्हि तत्र विधेयेन सह एतस्य उत्तर सूत्रे गतस्य प्रत्यय पदस्य समानाधिकरण्यं भवति। समानाधिकरण्यं नाम समान विभक्तिकत्वम् इत्यर्थः। यतोहि भवन्तः जानन्ति संज्ञा सूत्रेषु संज्ञासंज्ञिनो प्रायः सर्वत्रापि समान विभक्तिकत्वं दृश्यते। नाम प्रथमा विभक्ति संज्ञायां भवति। एवं च संज्ञिनी अपि प्रथमा विभक्ति भवति। वृद्धिरादे च देङ्गुणः इत्यादिषु अस्माभिः संयोगा सुप्तिगन्तं पदं हलोऽन्तरा संयोगः इत्यादिषु द्रष्टुं शक्यते। तर्हि चन्द्रकलाकारः किं कथयति कथं संज्ञात्वपगमः तदा सा वदति उत्तरसूत्रेषु नाम अधिकारसूत्रस्य लक्षणं तु इदमेव खलु उत्तरोत्तरम् अधिक्रियते इति अधिकारसूत्रम्। अथवा तत्र एवमपि लक्षणं परिष्कृतं कर्तुं शक्यते स्वस्थले लक्ष्य संस्कार वाक्यार्थ बोध अजनकत्वे सति। नाम अधिकारसूत्राणि यानि भवन्ति तानि स्वस्थले लक्ष्य संस्कारक वाक्यार्थ बोधं न कुर्वन्ति। अतएव तत्र लक्षणे स्वस्थले लक्ष्य संस्कार वाक्यार्थ बोधजनकत्वे सति सोत्तरवर्ती विधिशास्त्रैः एकवाक्यतापन्नत्वम् अधिकारत्वम् इति। नाम विधिसूत्रैः सह अधिकारसूत्राणां संज्ञासूत्राणां परिभाषासूत्राणाम् एकवाक्यता भवति। एकवाक्यतया एव लक्ष्य संस्कारक वाक्यबोधं वाक्यार्थबोधम् इमानि अधिकारसूत्राणि कुर्वन्ति। तर्हि उत्तरसूत्रैः सह तत्र प्रत्ययः इति उपतिष्ठते। विधेय समानाधिकरण्य निर्देशात् संज्ञात्व अवगमः। तथैव अत्रापि प्राक्कडारात् समासः इत्यत्रापि समासः इति प्राक् समासः इति उत्तर समास विधायकेषु सूत्रेषु उपतिष्ठते। अतः
तत्र समासः भवति, तत्पुरुषः समासः। एवं तर्हि किम् आगतम्? उत्तरसूत्रेषु समासस्य विधेयेन सह सामानाधिकरण्यात् तत्र संज्ञात्व अवगमः भविष्यति इति एतादृशं व्याख्यानं गुरुभिः कदाचित् कृतमासीत्। अतः एवं रीत्या संज्ञात्व व्यवहारः तत्र कर्तुं शक्यः। किंच भगवता भाष्यकारेण प्राक्कडारात् समासः इति सूत्रस्य प्रपञ्चावसरे प्राग्ग्रहणं किमर्थम् इति तत्र प्रश्नः अकारि। तत्प्रश्ने कृते सति कथयति तत्र यदि प्राग्ग्रहणं न क्रियते चेत् तदानीं समास संज्ञा विशेष संज्ञां नाम अव्ययीभावादि संज्ञाः समास संज्ञां बाधेरन् इति तत्र भाष्यस्य प्राक्कडारात् समासः इति सूत्रे मन्ये पंक्तिरस्ति यथाहं स्मरामि। नाम तत्र भगवता भाष्यकारेण उक्तमस्ति अव्ययीभावादि संज्ञाः समास संज्ञां बाधेरन् यदि प्राग्ग्रहणं सूत्रे न क्रियते। इदानीं तत्र मदीयः तत्र संकेतः तत्र अस्ति। नाम भगवता भाष्यकारेण किं पदं प्रयुक्तम्? अव्ययीभावादि संज्ञाः समास संज्ञां बाधेरन् इत्युक्तमस्ति। नाम भगवता भाष्यकारेण तत्र समास संज्ञा इति व्यवहारः कृतः अस्ति। अतः तद् व्यवहार बलात् अस्माभिः अवश्यं एतस्य सूत्रस्य यथा नागेश भट्टेन प्रत्ययः इत्यत्र संज्ञाधिकारः इति व्याख्यानं कृतमस्ति, तथैव प्रकृतेपि प्राक्कडारात् समासः इत्यस्मिन् सूत्रे संज्ञाधिकारः इति व्याख्याय तत्र समास संज्ञा इति अवश्यं प्रतिपादनीयम्। एतावता अस्माभिः इदं ज्ञातं यत् व्याकरणशास्त्रे समास संज्ञा अपि अस्ति। तर्हि एतावता अस्माभिः चत्वारः बिन्दवः सम्पन्नाः। इदानीं अग्रे वयं किञ्चित् गच्छामः। समासस्य उपजीव्यं किमस्ति इति। इदानीं समासः व्याकरणशास्त्रे कुत्र प्रवर्तते, तस्य समासस्य उपजीव्यं किम्, किम् उपजीव्य समासः प्रवर्तते, तदा जानन्त्येव भवन्तः समर्थः पदविधिः इति सूत्रम् आयाति। पदसंबंधी विधिः समर्थाश्रितो बोधव्यः। पदसंबंधी यः विधिः भवति सः विधिः समर्थाश्रितः भवति। तर्हि सामर्थ्यम् उपजीव्य एव समासः प्रवर्तते। तर्हि किं नाम सामर्थ्यं? तद् अत्यन्तं टीकाकृद्भिः विस्तरेण चर्चा कृता अस्ति। तत्र व्यपेक्षा रूपं सामर्थ्यम्, एकार्थी भाव रूपं सामर्थ्यम् इति द्विविधं सामर्थ्यं प्रतिपादितमस्ति। किन्तु अस्माभिः वैयाकरणैस्तु एकार्थी भाव रूपं सामर्थ्यमेव स्वीक्रियते। तर्हि एकार्थी भाव सामर्थ्यस्य यल्लक्षणमस्ति तल्लक्षणं यथा सरलया बालमनोरमा टीकाकारेण प्रतिपादितमस्ति तथैव मया अत्र उच्यते। एकार्थी भाव सामर्थ्यं तु प्रक्रियादशायां प्रत्येकम् अर्थवत्वेन पृथक् पृथक् गृहीतानां पदानां समुदाय शक्त्या विशिष्टैकार्थ प्रतिपादकता रूपम् अथवा फलित रूपेण एवं वक्तुं शक्यते विशिष्टैकार्थ प्रतिपादकत्वमेव एकार्थी भावत्वम्। तर्हि विशिष्टा एका शक्ति तत्र समासाद् आयाति। तर्हि अस्माकं वैयाकरणानां निकाये विशिष्टा एव शक्ति समासे भवति।
तर्हि समासस्य उपजीव्यं सामर्थ्यं भवति। यत्र एकार्थी भाव रूप सामर्थ्यं भविष्यति तत्र समासः भविष्यति। यत्र एकार्थी भाव रूप सामर्थ्यं न भविष्यति तत्र समासः न भविष्यति। किंतु क्वचित् अस्माकं व्याकरण शास्त्रे असामर्थ्य समासः अपि दृश्यते। यथा असूर्यं पश्याः इत्यादिषु स्थलेषु असमर्थ समासः एवं च अनचीचः इत्यादिषु स्थलेष्वपि असमर्थ समासः अस्माभिः दृश्यते। किंतु तादृश असमर्थ समासः प्रामाणिकैरेव नाम वृद्ध व्यवहार बलाद एव अस्माभिः स्वीक्रियते, न तु असमर्थ समासः सार्वत्रिकः। समर्थे सत्येव अस्माकं समासः भवति, न तु असामर्थ्ये। राजपुरुषः राज्ञः पुरुषः इत्यादिषु स्थलेषु कथं तत्र एकार्थी भावस्य व्यवहारः कर्तुं शक्यः इति किञ्चित् अत्र विचार्यताम्। यतोहि अस्माकं वैयाकरणानां नये एकार्थी भावः समुदाये भवति, किन्तु समासः प्रक्रियादशायां क्रियते। तर्हि विशिष्टैकार्थत्वावच्छिन्न बोध विषयिणी या शक्तिरस्ति सा शक्ति तु समुदाये वर्तते। नाम समासे सत्यव एकार्थी भावः भवति किल, विग्रह अवस्थायां तु एकार्थी भावः न भवति। तत्र एकार्थकत्वं प्रतिपादयितुमेव न शक्यते। तत्र भिन्नं भिन्नं पदं भवति विग्रहे। तर्हि अस्माभिः वैयाकरणैः उच्यते यत्र एकार्थी भाव रूपं सामर्थ्यं भवति तत्रैव समासः जायते। किंतु राज्ञः पुरुषः इत्यत्र विग्रहे एकार्थोपस्थिति विषयता नास्ति। एकार्थोपस्थिति विषयत्वाभावात् तत्र कथं समासस्य न समासः षष्ठी तत्पुरुषः तत्र भविष्यति इति अस्माभिः वैयाकरणैः अवश्यं विचारणीयम्। यतोहि एकार्थोपस्थिति विषयता तावत् समुदाये भवति। समासे सत्येव एकार्थ उपस्थिति विषयता भवति, विग्रहे एकार्थोपस्थिति विषयकत्वं नास्ति। तस्मात् तत्र कथमस्माभिः वैयाकरणैः समासः कर्तुं शक्यते तदा एवं तत्र अस्माभिः वैयाकरणैः वक्तव्यं तत्र समुदाये विद्यमान एकार्थी भाव रूपं सामर्थ्यं विग्रहे आरोप्य तत्र समासः करणीयः इत्येव अस्माकं वैयाकरणानां सिद्धान्तः। यतोहि व्याकरणशास्त्रे आरोपेण बहूनि कार्याणि जायन्ते। आहार्य आरोपः एव अस्माकं वैयाकरणानाम् अस्ति। बाधकालिक इच्छाजन्यं ज्ञानम् आहार्य आरोपः भवति। नाम प्रत्यक्षं द्रष्टुं पारयामः। नाम श्रावण प्रत्यक्ष विषयता पृथक पृथक अर्थ उपस्थितानां पदानाम् अस्ति। नाम भिन्नार्थोपस्थिति विषयता तत्र विग्रहे भवति। एकार्थोपस्थिति विषयता तत्र नास्ति। तर्हि इदानीं पश्यन्तु, समुदाये एकार्थोपस्थिति विषयता अस्ति, विग्रहे भिन्नार्थोपस्थिति विषयता अस्ति। यतोहि विग्रहे राजपदार्थः राजानमेव बोधयति, पुरुष पदार्थः पुरुषमेव बोधयति। किंतु समासे सत्तु इदानीं राजत्वावच्छिन्नः राजसंबंधी पुरुषः एवं रीत्या तत्र बोधा भवति। तर्हि राजत्व विशिष्टः पुरुषः तत्र एकार्थोपस्थिति विषयता भवति। तर्हि इदानीं विग्रहे भिन्नार्थोपस्थितयोः भिन्नयोः सत्वात् तत्र कथं वृत्तिविग्रयोः समानार्थकत्वम् इति सिद्धान्तस्य तत्र उन्नयः। यतोहि वृत्तिविग्रयोः समानार्थकत्वम् इति कश्चन सिद्धान्तः अस्ति। यादृश अर्थः वृत्तेः वर्तते
तादृशेऽर्थः विग्रहस्यापि स्यात् खलु, किन्तु अत्र कुत्रापि एवं नास्ति। यत्र यत्र अस्माभिः समासः क्रियते तत्र सर्वत्रापि भिन्नार्थोपस्थिति विषयता एव भवति, एकार्थोपस्थिति विषयता तत्र न भवत्येव। कथं तत्र समासः? तदा सिद्धान्ते अस्माभिः वैयाकरणे उच्यते तत्र समुदाये एकार्थी भावस्य विग्रहे आरोप्य एकार्थी भावं तत्र विज्ञाय समासः अस्माभिः क्रियते। एतावता समासस्य उपजीव्यम् एकार्थी भाव रूप सामर्थ्यमस्ति, किन्तु अन्यैः मीमांसकैः तत्र समासे विशिष्टा शक्ति नाङ्गीक्रियते, अपितु तत्र अवयवार्थ एव शक्ति तैः अंगीकृता अस्ति। यदि तैः विशिष्टा शक्ति नाङ्गीक्रियते मीमांसकैः, भूषणसारे यथा विचारः अस्ति तथा किञ्चित् प्रस्तूय व्याख्यानस्य समापनम् अस्माभिः विधीयते। यदि समासे तत्र विशिष्टा शक्ति न स्वीक्रियते तदानीं मीमांसा शास्त्रे अरुणाधिकरण उच्छेदापत्तिः इति भूषणसारे कश्चन कल्पः आगतः अस्ति। तो अरुणया पिंगाक्षया एकहायिन्या सोमं क्रीणाति इत्यत्र वाक्ये स्व उपात्य वाक्ये अरुणस्य अनन्वयापत्तिः। यतोहि तत्र कः आशयः इति चेत् मीमांसा शास्त्रे तत्र अरुणाधिकरण प्रकरणस्य आरम्भः कृतः अस्ति। तस्य प्रकरणस्य आरम्भे किं कारणं? तर्हि इदमेव कारणं। तत्र अरुणया पिंगाक्ष्या एकहायिन्या सोमं क्रीणाति इति वाक्ये अरुण गुणस्य अमूर्तत्वात् तत्र क्रयण क्रियायाः अपि अमूर्तत्वात् तत्र अनन्वयापत्तिः। वस्तुतस्तु तेषामपि सिद्धान्तः आस्माकीनः अपि सिद्धान्तः यत् कारकाणां भावनान्वयः, कारकाणां भावनानां क्रियायाम् एव अन्वयः भवति, किन्तु अरुणया इति गुणस्य तत्र सोम क्रयणे तत्र साधनत्वेन अन्वयः कर्तुम् अशक्यः। अतः तत्र तैः किं क्रियते? तत्र पिंगाक्ष्यादि पिंगाक्षिपदे द्रव्ये अन्वय द्वारा क्रियायाम् अन्वयः तैः क्रियते। अतएव तस्य अन्वयस्य कृते तैः पार्ष्ठिकान्वय व्यवहारः इति क्रियते। इदानीं पश्यन्तु, अत्र अस्माकं कः पक्षः अस्ति? यदि तैः इदानीं पिंगाक्षी इत्यस्य द्रव्यवाचित्वं साधनीयमस्ति, तर्हि तत्र कः नियमः अस्ति? नाम अरुण गुणस्य द्रव्य द्वारा क्रियायाम् अन्वयः क्रियते चेत् तत्र मानं किम्? तदानीं तेषां तत्र किञ्चित् तस्मिन् प्रकरणे सूत्रं श्रूयते, अर्थैकत्वात् द्रव्यगुणयोः इत्यादिकम् अस्ति। अहं सम्यक् न स्मरामि। अतः तेन सूत्रेण तत्र सिद्धान्तः प्रतिपाद्यते यत्र तत्र गुणस्य द्रव्ये अन्वयः, द्रव्य द्वारा क्रियायाम् अन्वयः। किन्तु यदि मीमांसकैः समासे विशिष्टा शक्ति न स्वीक्रियते तदानीं पिंगाक्ष्यादि यौगिकानां द्रव्यवाचकत्वं साधयितुं तैः अशक्यम् इत्येव अस्माभिः वैयाकरणे प्रतिपाद्यते। पिंगाक्षी पदानां द्रव्यवाचकत्वं विशिष्टां शक्तिं नाङ्गीक्रियते तदानीं द्रव्यवाचकत्वं वक्तुं न शक्यते। कुतः वक्तुं न शक्यते इति चेत् पिंगे अक्षिणी यस्याः सा इति मधुवर्थे बहुब्रीहि, तत्र बहुब्रीहि समासः क्रियते अनेकमन्य पदार्थे। तर्हि बहुब्रीहि समासः संबंधे अर्थे एव भवति, संबंधिनी न भवति इति अस्माभिः यत्र ज्ञेयमस्ति। वैयाकरणानां नये अपि संबंध सामान्ये तत्र षष्ठ्यर्थ संबंधे एव बहुब्रीहि तत्र अस्ति, तथैव भूषणे प्रतिपादितम् अस्ति। अनेकमन्य पदार्थे इत्यनेन सूत्रेण तत्र षष्ठ्यर्थे संबंधे एव समासः भवति। तर्हि संबंधस्य लाभः अस्ति, संबंधिना तत्र द्रव्यस्य लाभः तेन सूत्रेण न भवति। तर्हि वैयाकरणानां कथं भविष्यति द्रव्यस्य लाभः? यदि षष्ठ्यर्थे संबंधे अनेकमन्य पदार्थे सूत्रेण समासः
तर्हि अस्माभिः वैयाकरणैः उच्यते एकार्थी भाव महिम्ना तत्र द्रव्यस्य लाभः भवति इति अस्माभिः उच्यते। किन्तु तैः मीमांसकैः एकार्थी भाव रूप सामर्थ्यं तत्र विशिष्ट शक्ति रूप सामर्थ्यं वा तैनांगीक्रियते। अतः तेषां मते तत्र संबंध मात्रस्यैव बोधः भवति, संबंधिनः गो पदार्थस्य तत्र बोधः न भवति। अतः तैः तत्र लक्षणा क्रियते, अर्थात गो संबंधिनी पिंगाक्ष्यादि पदानां द्रव्ये लक्षणा तैः क्रियते। अतः यदि द्रव्ये लक्षणा क्रियते चेत् तदानीं द्रव्यवाचकत्वं न सिद्ध्यति। द्रव्यवाचकत्वाभावे अरुणाधिकरण उच्छेदापत्तिः भवति इति तत्र भूषणे प्रतिपादितमस्ति। अतः कैश्चित् टीकाकृद्भिः तत्र द्रव्यवाचकत्वम् अस्माकं वैयाकरणैः यथा विशिष्टा शक्ति अंगीकृता अस्ति तद् व्याकरणानां सिद्धान्तम् अवलम्ब्य तैः मीमांसकैः द्रव्यवाचकत्वं साधितमस्ति इत्येकः पक्षः। कैश्चित् तत्र एवमपि व्याख्यायते, अन्या काचित् श्रुति तत्र आयाति पिंगाक्षी गौ वैश्वदेवी आमिक्षा इति रीत्या श्रुतिम् अवलम्ब्य तत्र सामानाधिकरण्यनुरोधेन पिंगाक्षी आदि पदानां द्रव्यवाचकत्वं साधितमस्ति। एवं रीत्यापि तै द्रव्यवाचकत्वं साध्यते। एवं च द्रव्यवाचकत्वं संसाध्य तत्र तस्मिन् द्रव्ये पिंगाक्षी पदे अरुण गुणस्य अन्वय द्वारा तत्र क्रयणक्रियायाम् अन्वयात् ते तेषां वाक्यार्थ बोधं कुर्वन्ति। किन्तु यदि तैः तत्र एकार्थी भाव महिम्ना द्रव्यवाचकत्वं नाङ्गीक्रियते तदानीम् अरुणाधिकरणस्य उच्छेदः अवश्यं भवति। तस्मात् तैरपि मीमांसकैः अस्माकमेव मतम् अवलम्बनीयम् इति एतावता समास विषयका एतावन्ताः विचाराः मया अत्र कृताः। समास भेदाः तत्र अस्माभिः न गम्यते, तत्र महान् विचाराः सन्ति। महान् विचारा नाम एकैकं सूत्रम् अधिकृत्य व्याख्यानम् अत्र कर्तुं न शक्यते, तत्र तु महान् कालः गच्छति। आवर्षं पाठ्यते खलु अस्माभिः समास प्रकरणं, तदा तस्य समाप्तिर्भवति। एतावता समास विमर्शः मया अत्र उपस्थापिता, यथा मया अधीतं यथा अवबुद्धं तथा अत्र उपस्थापितं। मत्कृते एतादृशम् अवसरं कल्पितवद्भ्यः सर्वेभ्यः आचार्येभ्यः मित्रेभ्यः अग्रज कल्पेभ्यः सर्वेभ्यः प्रणामान् विनिवेद्य अहं स्वव्याख्यानात् विरमामि। जयतु संस्कृतं, जयतु भारतम्। हरि ओम्। हरि ओम्। वस्तुतः प्रमोदस्य अयं विषयः वस्तुतः प्रौढं विषयं सरलया गिरा प्रत्यपीपदत् महोदयः। अतः गणस्य पक्षतः अहं धन्यवादं व्याहरामि। कृष्णानन्द अथवा नवीन महोदय अग्रे। महोदय अस्तु अस्तु अस्तु। इतः पर्यन्तं तत्र भवद्भिः यदुवीरस्वरूप वर्य महाभागैः समासविमर्शः इत्यस्मिन् विषये तत्र बहु सम्यक् निरटङ्कि। तान् इदानीम् अभिवन्द्य तत्र अस्मिन् विषये वक्तॄणां कश्चन प्रश्नः भवेत्। यदि प्रश्नान् प्रष्टुमिच्छन्ति ते हस्तोत्तोलनं कृत्वा आयान्तु इति प्रार्थये। अपर्णा महोदय। हरि ओम् महोदय, मम एकः प्रश्नः अस्ति समासविषये। समासः विग्रहविषये अलौकिकविग्रहवाक्यम् अनन्तरं लौकिकविग्रहवाक्यं द्वयोर्वैलक्ष्यं किम्? तदनन्तरं स्वपदविग्रह अस्वपदविग्रह द्वयमपि पर्यायपदं वा? लौकिक अलौकिक उच्यते उच्यते उच्यते। भवत्याः अत्र प्रश्नद्वयमस्ति। प्रथमः प्रश्नः अस्ति
लौकिक विग्रह अलौकिक विग्रहयोः कः भेदः इति प्रथमः प्रश्नः। द्वितीयः प्रश्नः तत्र अश्वपद विग्रह अविग्रहः इत्यत्र कः भेदः इत्येव किल। आम् महोदय, तदनन्तरं स्वपदविग्रहं लौकिकविग्रहं समानं वा? अश्वपदविग्रहम् अलौकिकविग्रहं पर्यायपदं वा इति उच्यते, क्रमेण उच्यते। आम्। इदानीं तत्र कौमुद्याम् एव पङ्क्तिः अस्ति, नाम विग्रहः द्विविधः। तत्र विग्रहस्य लक्षणं किमस्ति इत्युक्ते वृत्त्यर्थावबोधकं वाक्यं विग्रहः। वृत्तिः नाम कृत तद्धित समास एकशेष सनाद्यन्त धातुरूपा पञ्चवृत्त्याः। तर्हि तस्याः वृत्तेः अर्थावबोधकं यद् वाक्यं भवति तदेव विग्रहः इत्युच्यते। यथा राजपुरुषः इति वृत्तिः अस्ति, समासवृत्तिः अस्ति। इदानीम् अस्याः समासवृत्तेः अर्थः यदि ज्ञातुम् इष्टः तदानीम् अस्माभिः राजपुरुषः इत्यस्य कः अर्थः राजपुरुषः एव इति वक्तुं न शक्यते। राजपुरुषः इत्यस्य कः अर्थः इत्युक्ते तत्र विग्रहं कृत्वा अस्माभिः अर्थः वक्तव्यः, नाम राज्ञः पुरुषः राजपुरुषः। तर्हि यदा अस्माभिः राज्ञः पुरुषः इत्युच्यते सः एव लौकिक विग्रहः इति व्यवहारः। यदा तु राजन्ङस् पुरुषसु इति व्यवहारः क्रियते तदानीम् अलौकिक विग्रहः भवति। इदानीं पुनः प्रश्नः अत्र भवितुमर्हति, अयि भोः तत्र समास विधान प्रसंगे किमर्थम अलौकिक विग्रह वाक्यं क्रियते, कुतो न लौकिक वाक्ये एव समासो जायताम् इति कश्चन तत्र प्रश्नः कर्तुं शक्यः। तदानीम् अस्माभिः एवम् उच्यते, लौकिक विग्रह वाक्ये समासः कर्तुं शक्यः, तथापि सकल जन बोधाय अलौकिक विग्रहे एव समासः भवति। तत्र कारणमिदमस्ति, इदानीं षष्ठी सूत्रेण षष्ठी तत्पुरुषः समासः क्रियते। तर्हि षष्ठी सूत्रस्य कः अर्थः, षष्ठ्यन्तं सुबन्तं समर्थेन सह समस्यते इत्यर्थः अस्ति। इदानीं षष्ठ्यन्तं यदा अस्माभिः उच्यते तदानीं राजन्ङस् इत्येव वक्तव्यं, तदेव षष्ठ्यन्तम् अस्ति। यदि राज्ञः पुरुषः इति उच्यते चेत् तदानीं राज्ञः इत्यत्र षष्ठ्यन्तं सुबन्तं न दृश्यते। षष्ठ्यन्तम् अस्ति सत्यं, किन्तु सहज प्रतीतिर्न भवति। सर्वजन सुखेन यथा प्रतीतिः स्यात् तादृश प्रतीतिः तत्र न जायते। तस्मात् अलौकिक विग्रह वाक्ये एव समासः भवति। किंच क्वचित् विभक्ति नाम लोपः भवति। नाम यथा तत्र नपुंसकलिंग विषयकः शब्दः यत्र भवन्ति तत्र विभक्ति शून्यता भवति, तत्र सुबन्तत्वं न दृश्यते। नाम लौकिक विग्रह वाक्ये सुबन्तस्य अभावात् तत्र सूत्रस्य प्रवृत्तिर्न स्यात् इति इत्यपि तत्र आक्षेपः भवितुमर्हति। तस्मात् अलौकिक विग्रहे वाक्ये तत्र विभक्ति स्वतन्त्रेण श्रूयते इति कृत्वा सर्वत्रापि सुबन्तस्यैव समासः भवति इति कृत्वा तत्र अलौकिक विग्रह वाक्यस्य अपेक्षा अस्ति। अलौकिक विग्रह वाक्यस्य नाम तदर्थमस्ति यतोहि लोके तस्य व्यवहारः न भवति। अलौकिक विग्रह वाक्यस्य लोके व्यवहारः नास्ति। लोके विदितः व्यवहारः लौकिक व्यवहारः नाम लौकिक विग्रहः, यस्य व्यवहारः लोके विदितः नास्ति सः अलौकिक व्यवहारः नाम अलौकिक विग्रहः भवति। राजन ङस् पुरुषसु इति अलौकिक व्यवहारः, एतस्य व्यवहारः लोके न भवति किल, अतः अलौकिकः व्यवहारः। राज्ञः पुरुषः एतस्य भवति, अतः अयं लौकिक विग्रहः इति वक्तुं शक्यते। पुनः भवत्याः पृष्टमस्ति यत् अश्वपद विग्रहः एवं च अविग्रहो इत्यत्र कः भेदः। तर्हि नित्य समासस्य किं लक्षणम् इति तत्र प्रश्नस्य अभिप्रायः। नाम नित्य समासस्य किं लक्षणं, तदा अस्माभिः नित्य समासः द्विविधः, नित्यः अनित्यः इति रीत्या। तर्हि नित्य समासस्य लक्षणं भवति अविग्रहः
अस्वपद विग्रहो वा नित्य समासः। नाम यत्र नित्य समासः भवति तत्र विग्रह वाक्यं न भवति। विग्रह वाक्यं न लौकिक विग्रह वाक्यं भवति नैव अलौकिक विग्रह वाक्यं भवति। यत्र खलु अस्माभिः नित्य समासः अंगीक्रियते तत्र न लौकिक विग्रह वाक्यं भवति नैव च अलौकिक विग्रह वाक्यं भवति इति मंतव्यम्। किंच क्वचित् क्वचित् नित्य समासे विग्रहः प्रदर्श्यते तर्हि तत्र का गति? यतोहि इदानीम् अस्माभिः प्रतिपाद्यते अविग्रहः विग्रहः एव न भवति, अतएव तत्र लिख्यते अविग्रह अस्वपद विग्रहः। नाम नित्य समासस्य कदाचित् विग्रहः भवति किंतु स च विग्रहः अस्वपद विग्रहः भवति। अस्वपद विग्रहो नाम अन्येन पदेन समासः अन्येन पदेन विग्रहः इति अस्वपद विग्रहः। अस्वपद विग्रहस्य आशयः कः? अन्येन पदेन विग्रहः और अन्येन पदेन समासः इति अस्वपद विग्रहः भवति। यथा उदाहरणार्थं तत्र अव्ययी भाव समासः नित्य समासः किल? तत्र विभाषा इत्यस्य महाविभाषायाः अधिकारः नास्ति। यथा अधिहरि इत्यत्र अस्माभिः नित्य समासः एव अंगीक्रियते यतोहि महाविभाषा तत्र न गच्छति इति प्रतिपादितमस्ति। तर्हि किन्तु तत्रापि विग्रहः तु अस्माभिः क्रियते। कथं क्रियते? तत्र अधिहरि इति समासः किन्तु विग्रहः हरौ इति क्रियते। तर्हि किम् आगतम् एतावता? अन्येन पदेन समासः। अन्येन पदेन नाम अधि इत्यनेन समासः, विग्रहस्तु केवलेन हरौ इत्यनेन। एवं च अयं यः विग्रहः अस्ति स च अस्वपद विग्रहः इत्युच्यते। एवमेव बहुत्र अस्वपद विग्रहस्य स्थलानि उपलभ्यन्ते। इदानीं न स्मरामि बहूनि, किन्तु यत्र यत्र नित्य समासः तत्र तत्र एवमेव अस्वपद विग्रहो भवति। एवं तर्हि किं यद्भवती पृष्टवती तद् उत्तरं लब्धं वा? अपर्णा? आं महोदय, भवन्तः बहु सम्यक् प्रतिपादितवन्तः, बहु अहम् अवगतवती। उपकृष्णमपि अस्वपद विग्रहः खलु? एवमेवम् अव्ययी भाव समासे सर्वत्रापि एवमेव। आम्, अवगतवती। आम्, बहु धन्यवादः महोदय। धन्यवादाः। नरसिंहलु महाभाग। हरि ओम्, नमस्कारः। नरसिंहगारु नमो नमः। नमो नमः। बहु सुष्ठु प्रतिपादितः समासविमर्शः इत्ययं विषयः भवता मया पुनः एकवारं श्रोतुमिष्यते। तत्र राजपुरुषः इत्यस्य राज्ञः पुरुषः इति विग्रहः तत्र एकार्थी भावः कथं भवति इत्युक्तम्? एवं नाम अस्माकं वैयाकरणानां नये एकार्थी भावस्य तद् लक्षणं किम् अस्ति? सरलरीत्या अस्माभिः उच्यते तत्र विशिष्टैकार्थ प्रतिपादकत्वम् एकार्थी भावत्वम्। नाम एकार्थोपस्थिति विषयत्वम् एव एकार्थी भावत्वम् अस्ति। एकार्थ उपस्थिति इत्युक्ते द्वाभ्यां पदाभ्याम् एकः एव अर्थः अस्माभिः तत्र प्रतिपाद्यते। राजपुरुषः इत्यस्य समासे कृते सति राजसम्बन्धी पुरुषः राजत्वावच्छिन्ना पुरुषः वा इत्येव अस्माभिः, अथवा राजत्व विशिष्टा पुरुषः इति वा अर्थः क्रियते। अयं यः अर्थः अस्ति राजत्व विशिष्टा पुरुषः, अयम् अर्थः न केवलं राज्ञः इत्यस्य न वा केवलं पुरुषस्य वा, अपितु समुदायस्य अयम् अर्थः इति अस्माकं सिद्धान्तः। यदा तु राज्ञा पुरुषः इति विग्रह अवस्था भवति तदानीम् एतादृशः अर्थः राजत्वावच्छिन्नः राजविशिष्टा पुरुषः एवं भूतः अर्थः तत्र न आयाति। एवं च तत्र विग्रहे राजा राजानमेव बोधयति, पुरुषः पुरुषमेव बोधयति। तत्र राजविशिष्टा पुरुषः तत्र वैशिष्ट्यस्य लाभः विग्रहे न भवति, वैशिष्ट्यस्य लाभस्तु समासे एव भवति इति तत्र विग्रहे एवं च समासे भेदः अस्ति।
अस्तु किं सम्यक् सम्यक् अवगतम्। धन्यवादाः। धन्यवादः। पाण्ड्यमहाभाग। आचार्येभ्यः सादरं प्रणमांसि, विशिष्य मधुकेश्वरभट्टादिप्रमुखेभ्यः सर्वेभ्योऽपि विद्वद्भ्यः। यदुवीरस्वरूपशास्त्रिभिः अत्यन्तं वयं समासविषयः वैशद्येनेव वयं सर्वेपि प्राबोधिष्महि तैः। यदा ते साङ्गत्यं किञ्चित् प्रबोधयन्तः आसन् तदानीं मम इण्टर्नेट् सम्पर्कः विच्छित्तं गतः आसीत्। अतः कश्चित् संशयः अस्ति यत् समासस्य उपक्रमः भट्टोजीदीक्षितमहाभागैः का विभक्त्यर्थप्रकरणोत्तरं कृतः। सत्यं परन्तु मम अयं कश्चित् संशयः, कदाचित् मध्ये भाषणं मम विच्छित्तिर्जाता, अतः कदाचित् अहं श्रोतुं नाशकम् इत्यपि कदाचित् बीजं स्यात्। समासप्रकरणं पदानि संस्करोति नाम समासप्रकरणं पदानि संस्करोति एवं एवं न एकस्य शब्दस्य अपरेण पदेन सह समासं विधत्ते। परन्तु कारकप्रकरणं तु वाक्यं संस्कुरुते। तर्हि सुबन्त नाम शब्दप्रकरणोत्तरं समासप्रकरणं विधीयतां, तदुत्तरं विभक्त्यर्थप्रकरणं विधीयताम्। यतोहि सर्वाणि पदानि संस्कृतानि स्युः, अनन्तरं वयं वाक्यं परिशीलयेम इति भवितुमर्हति वा? भवता अत्र अयमाशयः, यतोहि कारकप्रकरणं वाक्यं निरूपयति, जी जी जी। तर्हि वाक्यार्थनिरूपणात् परं समासार्थनिरूपणे औचित्यं नास्ति, अपि तु सुबन्तनिरूपणात् परं समासार्थनिरूपणं स्यात् इति तत्र अभिप्रायः किल? वृद्धानां किं वा स्वारस्यं स्यात् इति किञ्चित् तदेव तत्र यदा भवन्तः तत्र समर्थापदविधि इति सूत्रं पश्यन्ति, तदानीं तत्र आरम्भे एव टीकाकृद्भिः लिख्यते विभक्त्यर्थं निरूप्य तदाश्रितसमासान् निरूपयिष्यन् इति लिखति तत्र। तर्हि विभक्त्यर्थं निरूप्य तत्र अस्माकं जिज्ञासा भवति, विभक्त्यर्थ आश्रित निरूपितं कार्यं किम् इति जिज्ञासा भवति किल? विभक्त्यर्थ आश्रित निरूपितं किं कार्यं? तर्हि झटित्येव समासस्य तत्र उपस्थितिः जायते। मया किं प्रतिपाद्यते इदानीं, यदा तत्र विभक्त्यर्थ आश्रितं निरूपितं किं कार्यम् इति यदा प्रश्नः भवति, तदानीं समासस्य उपस्थितिः भवति। अत एव अत्र अस्माभिः तत्र प्रसङ्गरूपसङ्गतेः सत्त्वात् विभक्त्यर्थनिरूपणात् परं समासार्थनिरूपणं भट्टोजीदीक्षितेन कृतम् इति अत्र प्रतिपाद्यते। सङ्गत्याः लक्षणं तु पूर्वं प्रतिपादितमस्ति। एवमेवम्, आमाम्। धन्यवादाः, प्रणामाश्च। धन्यवादाः। नवीन महोदय। हरि ओम्। हाँ, नमस्ते। जी जी। नवीन महोदय। श्रूयते वा? श्रूयते श्रूयते। अस्तु, धन्यवादाः। अत्र अस्माकं गणस्यास्य मार्गदर्शकेषु अन्यतमाः विद्यन्ते तत्र मधुकेश्वरभट्टमहाभागाः। ते अस्मिन् अवसरे किञ्चित् भाषन्तामिति अहम् अभ्यर्थये। उत्तमं व्याख्यानमासीत्। वस्तुतः एतादृशं व्याख्यानं वयं यदि शृणुमः, अपि च अन्ये यदि शृण्वन्ति, अस्माकं शास्त्रवैशारद्यमपि भवति, शास्त्रेषु वैशारद्यमपि सम्पादयितुं शक्नुमः। अपि च शास्त्रस्य काचित् परम्परा अपि वर्तते, तां परम्परामपि वयं ज्ञातुं शक्नुमः। अतः यतोहि एतेषां गुरवः वर्तन्ते, आचार्याः रमाकान्तपाण्डेयवर्याः, ते काशीस्थाः। यतोहि काशी परम्परा एव अति विशिष्टा परम्परा वर्तते। अतः तां परम्परां वयं अनेन माध्यमेन वयं ज्ञातुं शक्नुमः। अतः तेभ्योऽपि अहं धन्यवादम् अहं समर्पयामि। बहु उत्तमं व्याख्यानम् आसीत् इति। अस्तु, धन्यवादः। एवम् एवं
आचार्येभ्यः प्रणामः। मह्यम् एतादृशम् अवसरं कल्पितवन्तः। यतोहि एतादृशं व्याख्यानम् इति शृण्मः वस्तुतः शास्त्रस्य का परम्परा, यतोहि अस्माकम् इदानीं संस्कृतिम् इति वयं वदामः, किन्तु परम्पराया एव जीविता भवति संस्कृतिः। अपि च शास्त्रपरम्परायाः यत् जीवितिः अथवा जीवनं यद् वर्तते तत्तु गुरु मार्गदर्शनेनैव अथवा गुरूणां संसेवया एव प्राप्यते। अतः काचित् परम् अस्माकं सौभाग्यमासीत्। वस्तुतः गभीरः अयं विषयः, न केवल समासस्य विषये एव एतादृशं गभीरः विषयः वर्तते। केवल समासशब्दमाश्रित्य एव तैः सत्यं वस्तुतः व्याख्यानं कृतम्। सत्यं अतः सत्यं। पुनः पुनः समासशक्तिः न स्पृष्टा एव। सत्यम्। अस्तु, समापयामः कृष्णमूर्ति। अस्तु अस्तु धन्यवादाः। तत्र विद्वद्भिः वैयाकरणैः यदुवीरवर्यैः समासविमर्शः इत्यस्मिन् विषये बहु सम्यक् प्रत्यपादि तेभ्यः अस्माकं प्रार्थनाम् उदरीकृतवद्भ्यः भवद्भ्यः अहं कार्तज्ञं विनिवेदयामः। असकृदत्र आगत्य एतादृश विशिष्टव्याख्यानं कुर्वन्तु इति अहं पुनः याचे। अनन्तरं अत्र प्रश्नान् पृष्टवद्भ्यः सर्वेभ्योऽपि अहं कार्तज्ञं विनिवेदयामि। तथा च बहवः श्रोतारः संस्कृतप्रणयिनः अत्र भागम् ऊढवन्तः, तेभ्यः सर्वेभ्योऽपि अहं कृतज्ञतां प्रकाशयामि। पुनः प्रतिदिनं 9वादनतः 10वादनपर्यन्तम् अत्र कश्चन विशिष्टः कार्यक्रमः अत्र आयोज्यते। श्वः अपि राष्ट्रीय विचाराणां चर्चा अपि अत्र भविष्यति। तत्रापि सर्वेपि आगत्य भागं वहन्तु। तथा च तत्र परिचर्चायां वक्तृत्वेनापि भागं वहन्तु इति अहं सम्प्रार्थ्य इदानीं शान्तिमन्त्रेण कार्यक्रमं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। धन्यवादाः। शुभरात्रि।